नमो नमः सुहृज्जनाः। वादिप्रकरणे 30 पाठाः सम्पूर्णाः। अद्य 31तमः पाठः आरभ्यते। तत्र विगते पाठे अस्माभिः श्रुतं यद् आमन्तात् एधाम इति शब्दात् क्रीलिट् इत्यस्य अनुप्रयोगे सति एधाम क्रीलिट् इति जाते लिटः स्थाने तिङादेशे विधातव्ये क्रियधातोः हित्वात् परगामिनी क्रियाफले परस्मैपदे अपि प्राप्ते स्वरितहितः कर्तृभिप्राये क्रियाफले इति सूत्रेण तत्र आत्मनेपदस्यैव व्यवस्थार्थं सूत्रमुक्तम् आम प्रत्ययवत् क्रियोनुप्रयोगस्य इति। यस्य अर्थः उक्तः आम प्रत्ययस्य प्रकृतिभूतो यो धातुः तेन तुल्यम् अनुप्रयुज्यमानात् क्रियः अपि आत्मनेपदम् एव स्यात्। तेन यथा आत्मगामिनी क्रियाफले तथैव परगामिनी क्रियाफलेपि आत्मनेपदे एव प्रथम पुरुषैकवचने लिटः स्थाने तादेशे कृते तस्य स्थाने तस्य अर्थात् त इति प्रथम पुरुषैकवचनस्य प्रत्ययस्य स्थाने लिटस्तजयोरेशिरेच् इति सूत्रेण एष आदेशो विहितः। स च षित्वात् अनेकालशित् सर्वस्य इत्यनेन सर्वादेशो भवति। एवं च एधाम क्री ए इति रूपं जातम्। तत्र ए इति यः प्रत्ययः स आर्धधातुकसंज्ञकः तिंशित् सार्वधातुकम् इति प्राप्तं सार्वधातुकसंज्ञां बाधित्वा लिट् च इति सूत्रेण लिडादेशस्य तिङः आर्धधातुकसंज्ञा कृता। ए प्रत्ययः आर्धधातुकः अस्ति। तस्मिन् परे इगन्तम् अङ्गम् अस्ति क्री इति। तस्य अङ्गस्य सार्वधातुक अर्धधातुकयोः इत्यनेन गुणः प्राप्तः यणादेशं बाधित्वा। पूर्वं यण् प्राप्तो भविष्यति एकारे अचि परे इकः ऋडिकारस्य स्थाने तं गुणं बाधित्वा सार्वधातुकार्धधातुकयोः इत्यनेन इगन्तस्य अङ्गस्य क्रि इत्यस्य अर्धधातुके ए प्रत्यये परे गुणः प्राप्तः अस्ति। तस्य गुणस्य निषेधाय ए प्रत्ययस्य कित्वं विधीयते। कित् संज्ञायां सत्यां किङपि च इति गुणनिषेधो भविष्यति। कित् संज्ञा विधायकं सूत्रं वक्ति आचार्यः क्री ए इति स्थिते असंयोगाल् लिट् कित् असंयोगात् परः अपित् लिट् कित् स्यात्। सार्वधातुकमपित् इति सूत्रात् अपित् इति पदम् अनुवर्तनीयम्। तच्च लिट् इत्यस्य विशेषणम्। असंयोगात् इति पंचम्येकवचनान्तम् अपित् इति प्रथमैकवचनान्तम् लिट् प्रथमैकवचनान्तम् कित् प्रथमैकवचनान्तम्। अतः सूत्रस्य अर्थो भवति असंयोगात् परः यः अपित् लिट् स कित् भवति अर्थात् किद्वद् भवति। अत्र क्री ए इति स्थिते क्री इत्यत्र संयोगो नास्ति। क्री इति यः ऋडिकारः सः असंयोगः। तस्मात् असंयोगात् परः
यह पित् भिन्नः प्रत्ययः अस्ति कः ए इति प्रत्ययः लिटः आदेशः तः तस्य आदेशः एः अपित् यह लिट् सः ए इति प्रत्ययः तस्य कित् संज्ञा विहिता। यदि धातौ संयोगो भविष्यति यथा मंथ धातौ नकार थकारयोः संयोगः वर्तते तर्हि तस्मात् परस्य पिद् भिन्नस्यापि लिटः कित्वं न भविष्यति। यथा ममन्थे इत्यत्र मंथ धातोः परः यह लिडादेशः तस्य कित्वं नास्ति कुतः नकार थकारयोः संयोगात् परत्वात्। यदि लिडादेशस्य कित्वं स्यात् तर्हि मंथ इत्यस्य नकारस्य उपधाभूतस्य लोपः स्यात् अनिदितां हल उपधायाः किमिति इत्यनेन किन्तु स न भवति लिडादेशस्य कित्वाभावात्। अत्र असंयोगात् परः लिडादेशः ए इति प्रत्ययः अस्ति तस्य कित् संज्ञा विहिता कित् संज्ञायां सत्यां किङिति च इत्यनेन गुण निषेध हो जाता। क्री इति ऋकारस्य गुणो न भवति। गुण निषेधे कृते सति क्री ए इत्यत्र यणादेशस्तु प्राप्त एव यणादेशं बाधित्वा गुणः प्राप्तः आसीत् तस्य किङिति च इत्यनेन निषेधो जातः। पुनः अत्र यणादेशः प्राप्तः अस्ति। किंच क्री इति धातोः द्वित्वमपि प्राप्तमस्ति। लिटि धातोः रनभ्यासस्य अनभ्यास धात्ववयवस्य एकाचः प्रथमस्य द्वित्वं भवति। लिटि परे अत्र लिट् परः वर्तते ए तस्मिन् परे यः धातुः अभ्यास भिन्नः धात्ववयवः क्री इति स एव धातुः स एव तस्य अवयवः प्रथमः एकाच् तस्य क्री इत्यस्य द्वित्वम् अपि प्राप्तमस्ति। तत्र किं कर्तव्यं तत्र वक्तुं शक्यते यत् परत्वात् द्वित्वं बाधित्वा पूर्वं यण् कर्तव्यः यणादेशो विधेयः किन्तु पूर्वं यदि यणादेशो भविष्यति तर्हि ऋकारस्य यणि रेफे कृते धातुरूपं क्र इति भविष्यति। तत्र तु अच एव न अवशिष्टो भविष्यति तर्हि अजरहितत्वात् तस्य द्वित्वं कथं स्यात्। द्वित्वं भवति प्रथमस्य एकाचः एक अज विशिष्टस्य अचः अभावात् द्वित्वं संभवं न भविष्यति। अतः आचार्यैः उच्यते अत्र दुर्वचने ची इति सूत्रेण द्वित्वे कर्तव्ये पूर्वं यणादेशो न भविष्यति। सूत्रमस्ति किं दुर्वचने ची। कुतः अस्य सूत्रस्य आवश्यकता जाता इति उक्तम्। सार्वधातुकार्धधातुकयोः इति गुणो न किंति च इति निषेधात् पंक्तिरियं व्याख्यातैव असंयोगात् लिट् इत्यनेन ए प्रत्ययस्य कित् संज्ञायां सत्यां किंति च इत्यनेन निषेधे सति गुणो न भवति। ततः द्वित्वात् परत्वात् यणि प्राप्ते क्रिये इत्यत्र द्वित्वमपि प्राप्तम् अस्ति लिटि धातोरनभ्यासस्य इति किंच गुणः अपि प्राप्तः यणादेशः अपि प्राप्तः अस्ति इको यणचि इत्यनेन। तत्रापि द्वयोर्मध्ये परः अस्ति यणादेशः अतः परत्वात् द्वित्वं बाधित्वा यण एव प्राप्तः अस्ति। तत्र यणं बाधित्वा पूर्वं द्वित्वं विधातुं सूत्रमस्ति
दुर्वचने ची। सूत्रेस्मिन् पदद्वयं वर्तते, दुर्वचने अचि द्वे अपि सप्तम्येकवचनान्ते स्तः। अत्र स्थानिवदादेशो नल्विधौ इति सूत्रात् आदेशः इति पदम् अनुवर्तनीयम्। स्थानिवदादेशो नल्विधौ। अचः परस्मिन् पूर्वविधौ इति सूत्रात् अचः इति पदम् अनुवर्तनीयम्। न पदान्तद्विर्वचन वरेय लोप स्वर सवर्णानुस्वार दीर्घ जश्चर विधिषु इति सूत्रात् न इति पदम् अनुवर्तनीयम्। एतेषु त्रिषु पदेषु अनुवर्तितेषु शत्सु सूत्रस्य अस्य अर्थो भवति द्वित्व निमित्ते अचि परे अच आदेशो न स्यात् द्वित्वे कर्तव्ये वृत्ति नियमस्ति। अस्य सूत्रस्य व्याख्या विषये मत वैविध्यं वर्तते। भिन्नैः भिन्नैः आचार्यैः भिन्ना भिन्ना व्याख्या कृता वर्तते। जानन्ति भवन्तः तासां सर्वासां व्याख्यानाम् आधारः महाभाष्य रूपं अर्णव शास्त्रम् एव भवति। व्याकरणार्णव शास्त्रं वर्तते महाभाष्यं। तत्रैव सर्वे पक्षाः उक्ताः भवन्ति। तदेव आधृत्य व्याख्याकृद्भिः विविधाः व्याख्याः विधीयन्ते। अत्र काशिका कृतां व्याख्या भिन्ना अस्ति। तद् भिन्ना व्याख्या अस्ति कौमुदी कृता। संक्षेपतः काशिका कृतां का व्याख्या इति अस्माभिः ज्ञातव्यम्। तदनन्तरम् इयं कौमुदी व्याख्या अस्माभिः श्रोतव्या। स्थानिवत् सूत्रेण स्थानिवद् भावो विधीयते। अचः परस्मिन् इति सूत्रेणापि स्थानिवद् भावो भवति। न पदान्त सूत्रेण स्थानिवद् भावस्य निषेधः क्रियते। तदनन्तरं वर्तते इदं दुर्वचने च सूत्रम्। अत्रापि सूत्रे तेभ्यः सूत्रेभ्यः याः अनुवृत्तयः सन्ति ताः उक्ताः एव। स्थानिवत् सूत्रात् आदेशः अचः परस्मिन् इति सूत्रात् अचः न पदान्त इति सूत्रात् न इति एतानि पदानि अनुवर्तितानि सन्ति। काशिकाकृताम् अयम् आशयः यद् स्थानिवत् सूत्र प्रकरणे इदं सूत्रं वर्तते। अतः अस्य सूत्रस्य स्थानिवद् भाव प्रसंगानुकूल एव अर्थः कर्तव्यः। सः अर्थः कः भवति? अचः यः आदेशः सः स्थानिवद् भवति। किं भवति अनेन सूत्रेण? अजादेशस्य स्थानिवद् भावो भविष्यति। तत्र च रूपातिदेशः स्वीकृतः। अर्थात आदेशः स्थानिरूपतां प्रपद्यते। किंकाल पर्यन्तं? कालावधारणं वर्तते दुर्वचने कर्तव्ये। यावत् पर्यन्तं दुर्वचनं विधातव्यम् अस्ति, दुर्वचनं न जातम् अस्ति, तावत् पर्यन्तं भवति आदेशस्य स्थानिवद् भावः अर्थात रूपातिदेशः। स्थानि रूपं गृहीत्वा पूर्वं दुर्वचनं भविष्यति। तदनन्तरं दुर्वचने संजाते सति यः
अचः स्थाने आदेशः प्राप्तो भवति स भविष्यति। तर्हि तेषां मते अस्य सूत्रस्य अर्थः कः जातः? अजादेशः स्थानिवद् भवति दुर्वचने कर्तव्ये। अवधारितः अर्थः काशिकाकाराणां मते अनेन सूत्रेण स्थानिवद् भावो भवति, परन्तु कौमुदीकृतां व्याख्या तथा नास्ति। अनुवृत्तयस्तु ताः एव सन्ति, परन्तु कौमुदीकृतभिः अनेन सूत्रेण अजादेशस्य निषेधः क्रियते। अजादेशं कृत्वा तस्य स्थानिवद् भावो न विधीयते, अपितु अजादेशस्यैव तावत् पर्यन्तम् अवरोधः क्रियते यावत् पर्यन्तं द्वित्वकार्यं न संपद्यते। द्वित्वकार्ये संपन्ने सति तदनन्तरम् अजादेशो भविष्यति इति येषां मतम्। प्रक्षालनाद्धि पंकस्य दूरादस्पर्शनं वरम् इति न्यायेन अजादेशः एव पूर्वं न कर्तव्यः। पूर्वम् अजादेशं कृत्वा अनन्तरं तस्य स्थानिवद् भावं द्वित्व कार्य संपत्तिं यावत् स्थानिवद् भावं विधाय स्थानिरूपातिदेशं विधाय तदनन्तरं द्वित्वे संपन्ने सति पुनः आदेश रूपता स्वीकरणे गौरवम् अस्ति। यथा मध्ये मार्गे गमन काले मार्गस्य मध्ये पंकः भवति, तर्हि अस्माभिः किं क्रियते? अपरपक्षतः यस्मिन् भागे पंकः अस्ति तं भागं विहाय अन्यस्मात् भागात् अग्रे गमनं क्रियते अस्माभिः। न तु पंक मध्ये पदं निधाय पुनः अग्रे गत्वा पादलग्नस्य पंकस्य प्रक्षालनं क्रियते, तथा न क्रियते, अपितु पंकं परित्यज्य गमनं विधीयते। तथैव अत्रापि अस्मिन् पक्षे लाघवम् अस्ति। कस्मिन् पक्षे? आदेशस्य द्वित्व कार्य संपत्ति पर्यन्तं निषेध पक्षे। आदेशम् एव न अस्माभिः आदेशः एव न करिष्यते। आदेशं कृत्वा अनन्तरं तस्य स्थानिवद् भावेन रूपातिदेशं स्वीकृत्य स्थानिरूपं आनीय तस्य द्वित्वं कृत्वा तदनन्तरं पुनः आदेशरूपता संपत्तौ गौरवं भवति। अतः तं पक्षं विहाय अयं लघुः पक्षः, लाघवयुक्तः पक्षः कौमुदीकृतभिः स्वीकृतः। अस्मिन् पक्षे अपि सूत्रस्य या वृत्तिः कृता सा वृत्तिः कथं लभ्यते इति विचारणीयम्। दुर्वचने इति अचि इत्यस्य विशेषणं वर्तते। तत्र समासः अस्ति। कः समासः अस्ति? द्विः वचनं यस्मिन् तत् दुर्वचनम्। वचनम् इति ल्युडन्तं पदम् उच्यते इति वचनम्। कर्मणि ल्युट् बाहुल्कात् उच्यते इति वचनं। द्विः वचनं यस्मिन् तत् दुर्वचनम्। अर्थात
द्वित्व निमित्तम यस्मिन् परे सति यत् पर निमित्तम स्वीकृत्य द्वित्वम विधीयते तत् दुर्निमित्तम दुर्वचनम तच्च किम उच्यते अच दुर्निमित्तम यह अच अर्थात द्वित्वस्य निमित्तभूतः यह अच एवंच दुर्वचने इत्यस्य अर्थो जातः द्वित्व निमित्ते एतच्च अचि इत्यस्य विशेषणम् अस्ति अथ अर्थो भवति द्वित्व निमित्ते अचि परे अच आदेशो न भवति किं काल पर्यन्तं न भवति तत्र उच्यते दुर्वचने कर्तव्ये द्वित्वे कर्तव्ये अयम् अर्थः पुनः कुतः आगतः दुर्वचने इति पदं तु एकमेव अस्ति तस्य तु अर्थः कृतः द्वित्व निमित्ते तर्हि द्वित्वे कर्तव्ये अयम् अर्थः कुतः समासादितः इति आशंकायां ज्ञातव्यम् अस्माभिः यत् आचार्यैः व्याख्याकृतैः सूत्रेऽस्मिन् दुर्वचने इति पदस्य आवृत्तिः विहिता एकस्य दुर्वचने इत्यस्य निमित्त सप्तम्याश्रयणात् द्वित्व निमित्ते इत्यर्थः अपरस्य दुर्वचने इत्यस्य विषय सप्तम्याश्रयणात् द्वित्व विषये द्वित्वे कर्तव्ये इत्यर्थः संजातः एवं च सूत्रस्य अर्थः निर्गलितः द्वित्व निमित्ते अचि परे अच आदेशो न स्यात् द्वित्वे कर्तव्ये द्वित्व विधानानन्तरं तु भवति अजादेशः अत्र क्री ए इत्यवस्थायां द्वित्वस्य निमित्तं वर्तते ए इति प्रत्ययः लिडादेशत्वात् द्वित्वे निमित्तम् अस्ति लिट् तस्य आदेशः वर्तते तः तस्य आदेशः अस्ति एः एः अपि द्वित्व निमित्तम् अस्ति तस्मिन् अचि एकारे परे यह अजादेशः प्राप्तः ऋडिकारस्य यणादेशः प्राप्तः स तावत् पर्यन्तं न भवति यावत् द्वित्वं न संजायते अतः पूर्वं द्वित्वं भवति क्रि इत्यस्य लिटि धातोरनभ्यासस्य इत्यनेन द्वित्वे कृते क्रि क्रि ए इति रूपं तत्र अभ्यास कार्यं वक्ष्यते अग्रे अभ्यास कार्ये कृते च क्रि ए इति रूपं अनन्तरम् एकारे अचि परे ऋकारस्य यणादेशो भवति यणादेशे जाते चक्रे इति रूपं सिद्ध्यति अत्र सूत्रार्थ विचार प्रसंगे इदं विचारणीयं यत् दुर्वचने अचि अजादेशो न भवति द्वित्वे कर्तव्ये इति यः अर्थः उक्तः तत्र अयं प्रश्नः यत् दुर्वचने इत्यस्य पदस्य द्वित्वे कर्तव्ये अयमेव अर्थः क्रियताम् आवृत्तिर्मा भूत् दुर्वचने इति पदस्य तर्हि सूत्रार्थः कः भविष्यति अचि परे अच आदेशो न भवति द्वित्वे कर्तव्ये तथापि अत्र सूत्रार्थः संघटते अच परः अस्ति एकारः तस्मिन् परे अचः ऋकारस्य आदेशः यण् न भविष्यति अर्थात पूर्वं द्वित्वं भविष्यति पश्चात् भविष्यति यण् तावतापि अर्थेन इष्टं सिद्धं किमर्थं दुर्वचने इति पदम् आवर्त्यते तस्य द्वौ अर्थौ विधीयते अर्थात द्वित्व निमित्ते इति न वक्तव्यं को दोषः तत्र समाधीयते यत् दिवु धातुः सनि प्रत्यये इच्छायां सन भवति धातोः समान कर्मणः कर्तृ समान कृतिकादिच्छायां वा धातोः कर्मणः समान कर्तृकादिच्छायां वा देवितुम् इच्छति दिदेविषति दुद्युषति इति रूपद्वयं सिद्ध्यति
कथम रूपद्वयं सिद्ध्यति? दिवु धातुः सनि यद्यपि दिव धातुः सेट वर्तते तथापि तस्माद् विहितस्य सनः इड विकल्पे न भवति। सनिवन्तर्थ भ्रश्च दम्भु श्री श्री यूर्णु भरज्ञपि सनाम इति सूत्रम पठिष्यते अस्माभिः सन्नन्त प्रकरणे। तेन सूत्रेण किं भवति? सनः इड विकल्पे न भवति। इति कृते दिदेविषति इति रूपं सिद्ध्यति। इड भावे तु दिव स इति वर्तते, तत्र सनः हलन्ताच्च इति सूत्रेण कित्वं विहितं। जलादिः सन् अस्ति, सः इक् समीपात् धलः परः अस्ति, इक् वर्तते दिवु धातौ इकारः, तस्मात् परः हल् वकारः, तस्मात् परः यः जलादिः सन् स कित् अस्ति। कित्वात् दिवः वकारस्य ऊढ आदेशो भवति। छो शूड अनुनासिके च इति सूत्रेण। ऊठी कृते रूपम जातम, वकारस्य स्थाने ऊठी, रूपम किं जातम? दि उ स। अत्र विचार्यताम्। अच अस्ति उकारः, तस्मिन् परे अजादेशः प्राप्तः, दि इति इकारस्य स्थाने यण् यकारः, सः यण् न भविष्यति। कस्मात्? यतो हि सनि परे द्वित्वं प्राप्तम् अस्ति सन्यङ्गो इति सूत्रेण। सन्नन्तस्य द्वित्वं भवति। द्वित्वे कर्तव्ये अचि परे अजादेशो न भविष्यति, अर्थात पूर्वं द्वित्वं भविष्यति। यदि पूर्वं द्वित्वं भविष्यति तदा प्रथमस्य एकाचः दि इत्यस्य भविष्यति। दि इत्यस्य द्वित्वे कृते दिद्यूषति इति रूपं सेत्स्यति, तच्च अनिष्टम् अस्ति। इष्टं रूपं किमस्ति? दुद्यूषति। तत् कथं सिद्धेत्? यदा द्विर्वचने इति पदम् आवर्त्यते, आवर्त्य अर्थः क्रियते द्वित्व निमित्ते अचि परे, अच आदेशो न भवति द्वित्वे कर्तव्ये, तदा धी उ स अत्र दुर्वचने च इति सूत्रं न प्रवर्तते। यतो हि अत्र यः अच वर्तते उकारः, सः द्वित्व निमित्तं नास्ति। द्वित्व निमित्तं कः अस्ति? सन् प्रत्ययः, सः अच नास्ति। अच अस्ति उकारः, सः द्वित्व निमित्तं नास्ति। अतः तत्र इदं सूत्रं न प्रवर्तते। तस्मात् तत्र पूर्वं यणादेशो भवति। यणादेशे कृते द्यू इति रूपं जायते, तस्य द्वित्वं भवति। द्वित्वे कृते दुद्यूषति इति रूपं सिद्ध्यति। अतः अत्र द्विवचने इति पदस्य अनुवृत्तिः आवश्यकी वर्तते। आवृत्तिः आवश्यकी वर्तते। आवृत्त्या अर्थद्वयं तस्य अस्ति, तद्वयम् अपि अनिवार्यम् अस्ति। एवं च सूत्रार्थः संजातः स च प्रयोगेऽस्मिन् क्रिये इत्यत्र अस्माभिः घटितः कृतः अर्थः घटितः। अर्थे घटिते क्रि इत्यस्य पूर्वं द्वित्वे क्रि क्रि ए इत्यत्र पूर्वस्य क्रि शब्दस्य पूर्वोऽभ्यासः इति अभ्यास संज्ञा क्रियते। तत्र यः ऋकारः तस्य वक्ष्यमाणेन सूत्रेण उरत् इत्यनेन अत्वं विधीयते। स च अकारः उरन् रपरः इत्यनेन रपरः सन् प्रवर्तते। ऋकारस्य स्थाने जायमानः यः अण् सः रपरः सन् प्रवर्तते। अतः ऋकारस्य स्थाने यः अकारः सः रपरः सन् अर् इति रूपेण आदेशो भवति। ऋकारस्य अर् इति आदेशे कृते कर् क्रि इति रूपं जातम्। तत्र अभ्यासे हलादिः शेषः इत्यनेन रेफस्य
लुपो भवति क क्री ककारस्य वक्ष्यमाणेन कुहोश्चुः इति सूत्रेण चुत्वं भविष्यति चकारः चक्री ए यानी चक्रे इति रूपम् अतस्य एधाम इति सुबन्तेन पदेन सह संयोगे एधाम चक्रे अत्र एधाम इति पदम पदान्तः मकारः तस्य मकारस्य मोनुस्वारः इति अनुस्वारो भवति तस्य अनुस्वारस्य अनुस्वारस्य ययि परसवर्णः इति परसवर्णो भवति वा पदान्तस्य इति विकल्पेन परसवर्णे परः वर्तते चकारः तस्य सवर्णः अनुनासिकः इयकारो भवति एधाय चक्रे इति रूपं जायते परसवर्णाभावे अनुस्वार एव भवति एधां चक्रे इत्यपि रूपं जायते अत्र यानि सूत्राणि प्रवर्तितानि तानि अग्रे व्याख्यातव्यानि अद्य पाठस्य अत्रैव विरामो विधेयः पुरत् कुहोश्चुः इति सूत्रे व्याख्यातव्ये अवशिष्टे एतयोः सूत्रयोः व्याख्यानम् अग्रिमे पाठे भविष्यति। ओम शांति शांति शांति।